द्वात्रिंशत् गणपति ध्यान श्लोक। श्री बालगणपति। करस्तकदलीच्यूतपनसे क्षुकमोदकं बालसूर्यनिभं वन्दे देवं बालगणाधिपम्। श्री तरुणगणपति। पाशाङ्कुशापूपकपित्तजम्बूस्वदन्तशालीक्षुमपि स्वहस्ते दत्ते सदा यस्तरुणारुणाभः पायात्सयुष्मांस्तरुणो गणेशः। श्री भक्तगणपति। नारीकेळाम्रकदळीगुडपायसधारिणं शरश्चन्द्राभवपुषं भजे भक्तगणाधिपम्। श्री वीरगणपति। वेताळशक्तिशरकार्मुकचक्रखड्गखट्वाङ्गमुद्गरगदाङ्कुशनागपाशान् शूलञ्च कुन्तपरशुं ध्वजमुद्वहन्तं वीरं गणेशमरुणं सततं स्मरामि। श्री शक्तिगणपति। आलिङ्ग्य देवीं हरिताङ्गयष्टिं परस्पराश्लिष्टकटिप्रदेशं सन्ध्यारुणं पाशस्तृणीवहन्तं भयापहं शक्तिगणेशमीडे। श्री द्विजगणपति। यं पुस्तकाक्षगुणदण्डकमण्डलु श्रीविद्योतमानकरभूषणमिन्दुवर्णं स्तम्भेरमाननचतुष्टयशोभमानं त्वां यः स्मरेद्विजगणाधिपते स धन्यः। श्री सिद्धगणपति। पक्वचूतफलपुष्पमञ्जरीरिक्षुदण्डतिलमोदकैः सह उद्वहान् परशुमस्तु ते नमः। श्री समृद्धियुतहेमपिङ्गळ। श्री उच्छिष्टगणपति। नीलाब्जदाडिमी वीणाशाळीङ्गुञ्जाक्षसूत्रकं दददुच्छिष्टनामायां गणेशः पातु मे चकः। श्री विघ्नगणपति। शङ्खेक्षुचापकुसुमेषु कठारपाशचक्र स्वदन्तसृणिमञ्जरीकाशराब्ध्यैः पाणिश्रितैः परिसमीहितभूषण श्रीविघ्नेश्वरो विजयते तपनीयगौरः। श्री क्षिप्रगणपति। दन्तकल्पलतापाशरत्नकुम्भाङ्कुशोज्ज्वलं बन्धूककमनीयाभं ध्यायेत् क्षिप्रगणाधिपम्। श्री हेरम्बगणपति। अभयवरदहस्तः पाशदन्ताक्षमाला शृणिपरशुदधानो मुद्गरं मोदकञ्च फलमधिगतसिंह पञ्चमातङ्गवक्त्रो गणपतिरतिगौरः पातु हेरम्बनामा। श्री लक्ष्मीगणपति। बिभ्राणः शुकबीजपूरमिलन्याणिक्यकुम्भाकुशान् पाशं कल्पलताञ्च खड्गविलसज्ज्योतिः सुधानिर्झरः श्यामेनाप्तसरोरुहेण सहितं देवीद्वयं चान्तिके गौराङ्गो वरदानहस्तसहितो लक्ष्मीर्गणेशो ववात्। श्री महागणपति। हस्तीन्द्राननमिन्दुचूडमरुणच्छायां त्रिनेत्रां रसादाश्लिष्टं प्रियया सपद्मकरया स्वाङ्कस्थया सन्ततं बीजापूरगदेक्षुकार्मुकलसच्चक्राब्जपाशोत्पल व्रीह्यग्रस्वविषाणरत्नकलशान् हस्तैर्वहन्तं भजे। श्री विजयगणपति। पाशाङ्कुशस्वदन्ताम्रफलवानाखुवाहनः विघ्नं निहन्तु नः सर्वं रक्तवर्णो विनायकः। श्री नृत्तगणपति। पाशाङ्कुशापूपकुठारदन्तचञ्चत्खराक्लुप्तवराङ्गुलीकं पीतप्रभं कल्पतरोरधस्थं भजामि नृत्तोपपदं गणेशम्। श्री ऊर्ध्वगणपति। कल्हारशालिकमलेक्षुकचापबाणदन्त
प्ररोहकगदी कनकोज्ज्वलाङ्गः आलिङ्गनोद्यतकरो हरिताङ्गयुष्ट्या देव्या करोतु शुभमूर्ध्वगणादिपो मे। श्री एकाक्षर गणपति। रक्तो रक्ताङ्गरागाङ्कुशकुसुमयुतस्तुन्दिलश्चन्द्रमौलिः नेत्रैर्युक्तस्त्रीभिर्वा मनकरचरणो बीजपूरं दधानः हस्ताग्राक्लुप्तपाशाङ्कुशरदवरदो नागवक्त्रो हि भूषो देवः पद्मासनस्थो भवतु सुखकरो भूतयो विघ्नराजः। श्रीवरगणपति। सिन्धूराभमिभाननं त्रिनयनं हस्ते च पाशाङ्कुशौ बिभ्राणां मधुमत्कपालमनिशं साध्विन्दुमौलिं भजे पुष्ट्याश्लिष्टतनुं ध्वजाग्रकरया पद्मोल्लसद्दस्तया तद्योन्याहितपाणिमात्तवसुमत्पात्रोल्लसत्पुष्करम्। श्रीत्र्यक्षकर गणपति। गजेन्द्रवदनं साक्षाच्चलत्कर्णसुचामरं हेमवर्णं चतुर्बाहुं पाशाङ्कुशधरं वरं स्वदन्तं दक्षिणे हस्ते सव्ये त्वाम्रफलं तथा पुष्करैर्मोदकं चैव धारयन्तन्मनुस्मरेत्। श्री क्षिप्रप्रसाद गणपति। द्रुतपाशाङ्कुशकल्पलतास्वरदश्च बीजपूरयुतः शशिशकलकलितमौलिस्त्रीलोचनोरुणश्च गजवदनः भासुरभूषणदीप्तो बृहदुदरः पद्मविष्टरोल्लसितः विघ्नपयोधरपवनः करधृतकमलः सदास्तु मे भूत्यै। श्री हरिद्रा गणपति। हरिद्राभं चतुर्बाहुं करीन्द्रवदनं प्रभुं पाशाङ्कुशधरं देवं मोदकं दन्तमेव च भक्ताभयप्रदातारं वन्दे विघ्नविनाशनम्। श्री एकदन्तगणपति। लम्बोदरं श्यामतनुं गणेशं कुठारमक्षस्रजमूर्ध्वगात्रं सलड्ढुकं दन्तमदः कराभ्यां वामेतराभ्यां च दधानमीडे। श्री सृष्टिगणपति। पाशाङ्कुशस्वदन्ताम्रफलवानाखुवाहनः विघ्नं निहन्तु नः शोणः सृष्टिदक्षो विनायकः। श्री उद्दण्डगणपति। कल्हाराम्बुजबीजपूरकगदादन्तेक्षुचापं सुमं बिभ्राणो मणिकुम्भशालिकलशो पाशं शृणिं चाब्जकं गौराङ्ग्या रुचिरारविन्दकरया देव्या समालिङ्गतः शोणाङ्गः शुभमातुनोतु भजतामुद्दण्डविघ्नेश्वरः। श्री ऋणमोचक गणपति। पाशाङ्कुशोदन्तजम्बूदधानः स्फाटिकप्रभः रक्तांशुको गणपतिर्मुधे स्याद्ऋणमोचकः। श्री डुण्डिगणपति। अक्षरमालां कुठारं च रत्नपात्रं स्वदन्तकं धत्ते करैर्विघ्नराजो डुण्डिनामामुदेस्तु नः। श्री द्विमुखगणपति। स्वदन्तपाशाङ्कुशरत्नपात्रं करैर्दधानो हरिनीलगात्रः रक्तांशुको रत्नकिरीटमालीर्भूत्यै सदा मे द्विमुखो गणेशः। श्री त्रिमुखगणपति। श्रीमत्तीक्ष्णशिखाङ्कुशाक्षवरदान् दक्षे ददानः करै पाशं चामृतपूर्णकुम्भमभयं वामे दधानो मुदा पीठे स्वर्णमयूरविन्दविलसत्सत्कर्णिकाभासुरे स्वासीनस्त्रिमुखः पलाशरुचिरो नागाननः पातु नः। श्री सिंहगणपति। वीणां कल्पलतामरीं च वरदं दक्षे विधत्तेर्करैर्वामे तामरसञ्चरत्नकलशं सन्मञ्जरीं चाभयं शुण्डादण्डलसन्नृगेन्द्रवदनः शङ्खेन्दुगौरः शुभो दिव्यद्रत्ननिभांशुको गणपतिः
पायादपायात्सनः। श्रीयोगगणपति। योगारूढो योगपट्टाभिरामो बालार्कभश्चेन्द्रनीलांशुकाढ्यः पाशेक्षक्षान् योगदण्डं दधानो पायान्नित्यं योगविघ्नेश्वरो नः। श्रीदुर्गागणपति। तप्तकाञ्चनसङ्काशश्चाष्टहस्तो महत्तनुः दीप्ताङ्कुशं शरं चाक्षं दन्तुदक्षे वहन्करैः वामे पाशं कार्मुकं चलताञ्जम्बुधरत्करैः रक्तांशुकः सदा भूयाद्दुर्गा गणपतिर्मुदे। श्रीसङ्कष्टहर गणपति। बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दी वरहस्तां गौराङ्गीं रत्नशोभाढ्यां दक्षेऽङ्कुशवरदानं वामे पाशं च पायसं पात्रं नीलाङ्कुशकलसमानः पीठे पद्मारुणे तिष्ठन् सङ्कटहरणः पायात् सङ्कटपूगाद् गजाननो नित्यम्।